अभिवादये अहमस्मि ज्योतिः अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी ह्यः ईरान देशस्य प्रतिनिधिमण्डलेन सह मेलनम् अकरोत्। प्रधानमंत्री अब्रवीत् यत् ईरानेन सह भारतस्य सम्बन्धः अति महत्वपूर्णः वर्तते। असौ अब्रवीत् यत् व्यापार निवेश तैल सामुद्रिक पत्तन प्रभृति विविध विषयैः सह उभयोः देशयोः मध्ये द्विपक्षीय सम्बन्धान् दृढीकर्तुं विशिष्ट प्रयासाः विधेयाः। भारतम् ईरानम् अकथयत् यत् असौ पञ्चार्बुद डॉलर परिमितायां फरजादबी गैस परियोजनायां भारतस्य सह भागितायै आवश्यक प्रक्रियां जवयितुं प्रयासं कुर्यात्। उभयोः देशयोः संयुक्तोपवेशनस्य सहाध्यक्षं विदेशमंत्री सुषमा स्वराजः ईरानस्य वित्तमंत्री अली तबानिया च निर्व्यूढितवन्तौ। उभाभ्यां रेलवे प्रभृति क्षेत्रेषु सहयोगाय विमर्शनं कृतम्। ईरानः चाबहार पोतपतनस्य चाबहार मुक्त व्यापार क्षेत्रस्य च विकासाय भारतस्य सार्वजनिक निज क्षेत्रयोः सहभागितायै भारतं प्रार्थितवान्। अस्मिन् अवसरे विदेशमंत्री सुषमा स्वराजः समभाषीत् यत् चाबहार पोतपतनस्य विकासात् अफगानिस्तान देशं मध्यैशियां च भारतेन सह योजयितुं शक्यते, येन व्यापार वाणिज्येभ्यः प्रोत्साहनं लभ्येत्। राष्ट्रीय अन्वीक्षण संस्थानस्य NIA इत्यस्य लखनऊ शाखायाः भवनस्य शिलान्यास अवसरे ह्यः गृहमंत्री राजनाथ सिंहः अब्रवीत् यत् विगत षट् वर्षेषु अनया संस्थया अन्वीक्षितेषु प्रकरणेषु प्रतिशतकं 93% दण्डं लब्धम्। NIA विश्वस्तरीया संस्था वर्तते। सः अग्रे अकथयत् यत् उग्रवाद समस्याः प्रायः पर्याप्त नियन्त्रिताः सञ्जाताः। संप्रति द्रुतवार्ताः। आगामी जनवरी मासस्य प्रथम दिनांकात् 10 लक्ष रूप्यकादधिकं करयोग्याय राशि मर्जितवद्भ्यः जनेभ्यः LPG इंधन क्रमेण आंशिक मोचनस्य सुविधा समाप्यते। MTNL संस्थया उपभोक्तृभ्यः इनकमिंग रोमिंग इति भ्रमणकालिक अंतरागमन निःशुल्क सेवा आरब्धा। डिजिटल सप्ताहवसरे अस्मिन् दूरसंचार मंत्री रविशंकर प्रसादः अब्रवीत् यत् डिजिटल संप्रक्तये कार्यं जवीयते। तमिलनाडु प्रांतस्य दक्षिण जनपदेषु थुत्तुकडी कन्याकुमारी प्रभृतेषु अतिवृष्टेः जीवनं दुष्प्रभावितं जातमस्ति। जलवायु विभागेन आगामी दिवसाभ्यंतरे वृष्टिः अनुमीयते। ATS इति आतंकवाद निरोधी दलेन पाकिस्तान देशस्य कृते गुप्तचर कर्मणि कथित संलिप्तायै एकः भूतपूर्व सैनिकः राजस्थानस्य पोखरण क्षेत्रे निगृहीतः। गोवर्धन सिंह नामधेयः अयं जनः अब्रवीत् यदसौ धनम् आदाय सैन्याभियान सामरिक विषय सम्बद्ध सूचनाः पाकिस्तानं प्रति अप्रेषयत्। महाराष्ट्रस्य मुख्यमंत्रिणा देवेन्द्र फडणवीसेन पेट्रोलियम प्राकृतिक गैस राज्य मंत्रिणा धर्मेन्द्र प्रधानेन च सम्भूय ह्यः मुंबई परिशोधन क्षेत्रे भारतीय पेट्रोलियम इति निगमस्य अत्याधुनिकः अपरिष्कृत आसवन एकांशः राष्ट्राय समर्पितः। नेपालस्य त्रयाणां मुख्य राजनीतिक दलानां उपवेशने मधेसी जनानां नियोगम आलक्ष्य राजनीतिक समाधानाय तदनुरूप संविधान संशोधनाय च तत्सम्बद्ध विधेयकस्य सर्वसम्मत्या निर्माणाय निर्णयः संजातः। मध्य सीरियायां होम्स नगरे विस्फोटेन न्यूनातिन्यूनं 32 जनाः हताः, 32 अधिकैकशतं व्रणिताश्च अभूवन्। नाइजीरिया देशस्य मदागाली माइदुगुरी नगरयोः विपण्यां विस्फोटेभ्यः 50 जनाः निहताः। एते विस्फोटाः बोको हराम इति आततायी समूहस्य महिलात्मघातिभिः निष्पादिताः। विजय हजारे एक दिवसीय क्रिकेट प्रतियोगितायाः अन्तिमचक्रे ह्यः गुजरात प्रान्तेन देहली प्रदेशः 41.1 धावनांकैः पराजितः। ऑस्ट्रेलिया वेस्टइंडीज देशयोर्मध्ये बॉक्सिंग डे पंच दिवसीय क्रिकेट स्पर्धायाः तृतीये दिवसे ह्यः ऑस्ट्रेलिया द्वितीय पर्याये क्रीडक त्रय क्षति पुरस्सरं 81.1 धावनांकान् अर्जितवान्।
वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।